नमस्तस्मै गणेशाय सर्वविघ्नविनाशसे कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं स्तोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधि धिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणुदेवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतपेतालरक्षोभिर्गहैश्चापि न बाध्यते। इदं कवच यज्ञत्वा योजपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानसैः गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कद्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चिर्षीरितः त्रिष्टुप् विघ्नेशो देवता परिकीर्तिता गम्बीजशक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजादिरूढं त्रिनेत्रं पासां चैवाङ्कुशं वा वरदमभेदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु पालं पातु गजाननः क्षेत्रे गणपतिः पातु गजकर्णं श्रुति मम कपोतागणनादस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्दौ पातु गजस्कन्दो बाहु मे विघ्ननाशनः हस्ता रक्षतु हेरम्बो पक्षः पातु महाबलः हृदयं मे गणपति रुद्रं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पासुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे दुर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं गणनायक आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीसो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः सैरुत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीसो ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गडक्रीडो सन्धियोऽसुरवन्दितः पाशाङ्कुशभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः
సత్వం రజస్తమో వాచం బుద్ధిజ్ఞానం స్మృతిం దయాం ధర్మం చతుర్విధం లక్ష్మీం లజ్జాం కీర్తిం కులం వపుః ధనధాన్య గృహాన్ దారాన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తథా ఏకదంతోవతు శ్రీమాన్ సర్వతః శంకరాత్మజः సిద్ధిదం కీర్తిదం దేవి ప్రపట్టేన్నియతః శుచిః ఏకకాలం ద్వికాలం వా త్రికాలం వాపి భక్తితః न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभा मनोरथं तं तं प्राप्नोति सकलं षण्मासान्मात्रसंशयः मोहनं स्तम्भनाकर्ष मरणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी योजनपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौ गैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवर्धारा येद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्या पाठयेद्वापि तस्य सिद्धिकरे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवाय पराय च इति श्री रुद्रयामते पार्वती परमेश्वर संवादे एकाक्षर गणपति कवचं सम्पूर्णम्।